ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अभिनवापाठावल्याः द्वितीयभागस्य पञ्चदशः पाठः। पञ्चदशः अकारान्तः पुल्लिङ्गः पञ्चदश शब्दः प्रथमा विभक्तिः एकवचनं। पाठः अकारान्तः पुल्लिङ्गः पाठशब्दः प्रथमा विभक्तिः एकवचनं। पञ्चदशः विशेषणं पाठः विशेष्यः। पञ्च च दश च पञ्चदश पञ्चदशानां पूरणः पञ्चदशः। 15वां पाठ। युक्तिः शक्तेर्गरीयसी। युक्तिः इकारान्तः स्त्रीलिङ्गः युक्तिशब्दः प्रथमा विभक्तिः एकवचनं। शक्तेः इकारान्तः स्त्रीलिङ्गः शक्तिशब्दः पञ्चमी विभक्तिः एकवचनं। गरीयसी ईकारान्तः स्त्रीलिङ्गः गरीयसी शब्दः प्रथमा विभक्तिः एकवचनं। गरीयसी विशेषणं युक्तिः विशेष्यः। युक्ति शक्ति से बड़ी है। पंचभूतेषु वायुः प्रधानत्वेन प्रसिद्ध एव। पंचभूतेषु अकारान्तः नपुंसकलिङ्ग पंचभूतशब्दः सप्तमी विभक्तिः बहुवचनं। वायुः उकारान्तः पुल्लिङ्गः वायुशब्दः प्रथमा विभक्तिः एकवचनं। प्रधानत्वेन अकारान्तः नपुंसकलिङ्ग प्रधानत्वशब्दः तृतीया विभक्तिः एकवचनं। प्रसिद्धः अकारान्तः पुल्लिङ्गः प्रसिद्धशब्दः प्रथमा विभक्तिः एकवचनं एव अव्ययः। प्रसिद्धः विशेषणं वायुः विशेष्यः। पञ्चानां भूतानां समाहारः पञ्चभूतं तेषु पञ्चभूतेषु। प्रधानस्य भावः प्रधानत्वं तेन प्रधानत्वेन। पंचभूतों में वायु प्रधानत्व से प्रसिद्ध ही है। तेन विना प्राणिनां जीवनं न शक्यं। तेन सर्वनाम पुल्लिंग तत्शब्दः तृतीया विभक्तिः एकवचनं। विना अव्ययः प्राणिनां नकारान्तः पुल्लिङ्गः प्राणिन् शब्दः षष्ठी विभक्तिः बहुवचनं। जीवनम् अकारान्तः नपुंसकलिङ्ग जीवनशब्दः प्रथमा विभक्तिः एकवचनं। न अव्ययः शक्यम् अकारान्तः नपुंसकलिङ्ग शक्यशब्दः प्रथमा विभक्तिः एकवचनम्। उसके बिना प्राणियों का जीवन संभव नहीं। रविरपि तेजरूपो जनानाम् उपकारको वर्तते। रवि इकारान्तः पुल्लिङ्गः रविशब्दः प्रथमा विभक्तिः एकवचनम्। अपि अव्ययः तेजोरूपः अकारान्तः पुल्लिङ्गः तेजोरूपशब्दः प्रथमा विभक्तिः एकवचनं। जनानाम् अकारान्तः पुल्लिङ्गः जनशब्दः षष्ठी विभक्तिः बहुवचनम्। उपकारकः अकारान्तः पुल्लिङ्गः उपकारकशब्दः प्रथमा विभक्तिः एकवचनं। वर्तते वृतुवर्तने धातुः लट्लकार प्रथमपुरुषः एकवचनं। तेजोरूपः विशेषणं रविः विशेष्यः। उपकारकः विशेषणम्। तेजः रूपः यस्य सः तेजोरूपः। तेजोरूप सूर्य भी लोगों का उपकारक होता है। अथ कदाचित् संजातस्तयोर्विवादः। अथ अव्ययः कदाचित् अव्ययः संज्ञातः अकारान्तः पुल्लिङ्गः संज्ञातशब्दः प्रथमा विभक्तिः एकवचनं। तयोः सर्वनाम पुल्लिङ्ग तत्शब्दः सप्तमी विभक्तिः द्विवचनं। विवादः अकारान्तः पुल्लिङ्गः विवादशब्दः प्रथमा विभक्तिः एकवचनं। किसी समय उन दोनों के बीच विवाद हुआ। मम शक्तिरधिका इति एकैकः अवदत्। प्रमाणानि च अकथयत् स्वमतं समर्थयितुं। मम सर्वनाम अस्मत् शब्दः षष्ठी विभक्तिः एकवचनं। शक्तिः इकारान्तः स्त्रीलिङ्गः शक्तिशब्दः प्रथमा विभक्तिः एकवचनम्। अधिका आकारान्तः स्त्रीलिङ्गः अधिका शब्दः प्रथमा विभक्तिः एकवचनं। मम सर्वनाम अस्मत् शब्दः षष्ठी विभक्तिः एकवचनं। शक्तिः इकारान्तः स्त्रीलिङ्गः शक्तिशब्दः प्रथमा विभक्तिः एकवचनम्। अधिका आकारान्तः स्त्रीलिङ्गः अधिका शब्दः प्रथमा विभक्तिः एकवचनम्। इति अव्ययः एकैकः अकार सर्वनाम पुल्लिङ्ग एकशब्दः प्रथमा विभक्तिः एकवचनम्। अवदत् वदव्यक्तायां वाचि धातुः लङ्लकार प्रथमपुरुषः एकवचनं। प्रमाणानि
अकारान्तः नपुंसकलिंग प्रमाण शब्दः द्वितीया विभक्तिः बहुवचनं च अव्ययः अकथयत् कथवाक्य प्रबंधे धातुः लङ् लकार प्रथमपुरुषः एकवचनं स्वमतम् अकारान्तः नपुंसकलिंग स्वमत शब्दः द्वितीया विभक्तिः एकवचनं समर्थयितुम् अव्ययः अधिका विशेषणं शक्तिः विशेष्यः स्वस्य मतम स्वमतम तत् स्वमतम मेरी शक्ति अधिक है, मेरी शक्ति अधिक है, ऐसा एक एक करके बोला और अपने मत को समर्थन करने के लिए प्रमाणों को कहा। मारुतः अब्रवीत मारुतः अकारान्तः पुल्लिंगः मारुत शब्दः प्रथमा विभक्तिः एकवचनम् अब्रवीत ब्रूयं व्यक्तायां वाचि धातुः लङ् लकार प्रथमपुरुषः एकवचनं वायु बोला अहम उन्मूलयामि प्रबलानपि तरून् अहम सर्वनाम अस्मत् शब्दः प्रथमा विभक्तिः एकवचनम् उन्मूलयामि उत्पूर्वक मूल प्रतिष्ठायां धातुः लट्लकार उत्तमपुरुषः एकवचनं प्रबलान् अकारान्तः पुल्लिंगः प्रबल शब्दः द्वितीया विभक्तिः बहुवचनम् अपि अव्ययः तरून् उकारान्तः पुल्लिंगः तरु शब्दः द्वितीया विभक्तिः बहुवचनं प्रबलान् विशेषणं तरून् विशेष्यः। मैं प्रबल वृक्षों को भी उखाड़ता हूँ। मया निर्जिता इंद्रादयः देवा अपि मया सर्वनाम अस्मत् शब्दः तृतीया विभक्तिः एकवचनं निर्जिताः अकारान्तः पुल्लिंगः निर्जित शब्दः प्रथमा विभक्तिः बहुवचनं इंद्रादयः अकारान्तः इकारान्तः पुल्लिंगः इंद्रादि शब्दः प्रथमा विभक्तिः बहुवचनं देवाः अकारान्तः पुल्लिंगः देवशब्दः प्रथमा विभक्तिः बहुवचनं अपि अव्ययः इंद्र आदि येषां ते इंद्रादयः इंद्रादिः ते इंद्रादयः मेरे द्वारा इंद्रादि देव भी जीत लिए गए। मत्पुत्रः हनुमान अतीव विक्रांतः जगद्विख्यातः वीरः मत्पुत्रः अकारान्तः पुल्लिंगः मत्पुत्र शब्दः प्रथमा विभक्तिः एकवचनं हनुमान तकारान्तः पुल्लिंगः हनुमत् शब्दः प्रथमा विभक्तिः एकवचनं अतीव अव्ययः विक्रांतः अकारान्तः पुल्लिंगः विक्रांत शब्दः प्रथमा विभक्तिः एकवचनं जगद्विख्यातः अकारान्तः पुल्लिंगः जगद्विख्यात शब्दः प्रथमा विभक्तिः एकवचनं वीरः अकारान्तः पुल्लिंगः वीर शब्दः प्रथमा विभक्तिः एकवचनं मत्पुत्रः विक्रांतः जगद्विख्यातः वीरः विशेषणानि हनुमान् विशेष्यः। मम पुत्रः मत्पुत्रः जगति विख्यातः जगद्विख्यातः मेरा पुत्र हनुमान बहुत ही विक्रांत और जगद्विख्यात वीर है। त्वद्विना जीवन्ति प्राणिनः न पुनर्मद्विना इति त्वत् सर्वनाम युष्मत् शब्दः पंचमी विभक्तिः एकवचनं विना अव्ययः जीवन्ति जीव प्राणधारणे धातुः लट्लकार प्रथमपुरुषः बहुवचनं प्राणिनः नकारान्तः पुल्लिंगः प्राणिन् शब्दः प्रथमा विभक्तिः बहुवचनं न अव्ययः पुनः अव्ययः मत् सर्वनाम अस्मत् शब्दः पंचमी विभक्तिः एकवचनं विना अव्ययः इति अव्ययः तेरे बिना प्राणी जीवित रहते हैं मेरे बिना नहीं। एतदाकर्ण्य चण्डरश्मिरभाषत एतत् सर्वनाम नपुंसकलिंग एतत् शब्दः द्वितीया विभक्तिः एकवचनम् आकर्ण्य अव्ययः चण्डरश्मिः इकारान्तः पुल्लिंगः चण्डरश्मि शब्दः प्रथमा विभक्तिः एकवचनम् अभाषत भाषाव्यक्तायां वाचि धातुः लङ् लकार प्रथमपुरुषः एकवचनम्। इसको सुनकर सूर्य बोला चण्डाः रश्मयः यस्य सः चण्डरश्मिः। तृणान्यपि त्वम् उन्मूलयितुं न समर्थः तृणानि अकारान्तः नपुंसकलिंग तृणशब्दः द्वितीया विभक्तिः बहुवचनम् अपि अव्ययः त्वं सर्वनाम युष्मत् शब्दः प्रथमा विभक्तिः एकवचनम् उन्मूलयितुम् अव्ययः न अव्ययः समर्थः अकारान्तः पुल्लिंगः समर्थ शब्दः प्रथमा विभक्तिः एकवचनम्। तो घासों को भी उखाड़ने में समर्थ नहीं। अदृश्यम त्वद्रूपम
अदृश्यम अकारान्तः नपुंसकलिंग अदृश्य शब्दः प्रथमा विभक्तिः एकवचनं त्वद्रूपम् अकारान्तः नपुंसकलिंग त्वद्रूप शब्दः प्रथमा विभक्तिः एकवचनम् अदृश्यं विशेषणं त्वद्रूपं विशेष्यः न दृश्यम अदृश्यम तव रूपम त्वद्रूपम तेरा रूप अदृश्य है। अहम पुनर्जगत्त्रयं प्रकाशयामि स्वतेजसा अहम सर्वनाम अस्मत् शब्दः प्रथमा विभक्तिः एकवचनं पुनः अव्ययः जगत्त्रयम् अकारान्तः नपुंसकलिंग जगत्त्रय शब्दः द्वितीया विभक्तिः एकवचनं प्रकाशयामि प्रपूर्वक काश्रीदीप्तौ धातुः लट्लकार उत्तमपुरुषः एकवचनं स्वतेजसा सकारान्तः नपुंसकलिंग स्वतेजस् शब्दः तृतीया विभक्तिः एकवचनं जगतां त्रयं जगत्त्रयं तत् जगत्त्रयं स्वस्य तेजः स्वतेजः तेन स्वतेजसा मैं फिर अपने तेज से अपने प्रकाश से तीनों लोगों को प्रकाशित करता हूँ। मम उष्मतया एव जीवन्ति जन्तवः रोहन्ति च वनस्पतयः मम सर्वनाम अस्मत् शब्दः षष्ठी विभक्तिः एकवचनम् उष्मतया आकारान्तः स्त्रीलिङ्गः उष्मता शब्दः तृतीया विभक्तिः एकवचनम् एव अव्ययः जीवन्ति जीव प्राणधारणे धातुः लट्लकार प्रथमपुरुषः बहुवचनं जन्तवः उकारान्तः पुल्लिङ्गः जन्तुशब्दः प्रथमा विभक्तिः बहुवचनं रोहन्ति रुहबीजजन्मनि प्रादुर्भावे च धातुः लट्लकार प्रथमपुरुषः बहुवचनं च अव्ययः वनस्पतयः इकारान्तः पुल्लिङ्गः वनस्पतिशब्दः प्रथमा विभक्तिः बहुवचनं मेरे उष्णता से ही जंतु जीवित हो रहे हैं और वनस्पति उग रही हैं। कर्णादयः वीरा मे प्रसादात् जगज्जेतुं क्षमाः इति कर्णादयः इकारान्तः पुल्लिङ्गः कर्णादिशब्दः प्रथमा विभक्तिः बहुवचनं वीराः अकारान्तः पुल्लिङ्गः वीरशब्दः प्रथमा विभक्तिः बहुवचनं मे सर्वनाम अस्मत् शब्दः षष्ठी विभक्तिः एकवचनं प्रसादात् अकारान्तः पुल्लिङ्गः प्रसादशब्दः पंचमी विभक्तिः एकवचनं जगत् तकारान्तः नपुंसकलिङ्गः जगत् शब्दः द्वितीया विभक्तिः एकवचनं जेतुम् अव्ययः क्षमाः अकारान्तः पुल्लिङ्गः क्षमशब्दः प्रथमा विभक्तिः बहुवचनम् इति अव्ययः। कर्ण आदि येषां ते कर्णादयः ते कर्णादिः ते कर्णादयः कर्णादि वीर मेरे प्रसाद से ही जगत को संसार को जीतने में समर्थ हुए। अत्रांतरे तयोर दृष्टिपथमागतः कम्बलवान् कोऽपि पान्थः अत्रांतरे अव्ययः तयोः सर्वनाम पुल्लिङ्ग तत्शब्दः षष्ठी विभक्तिः द्विवचनं दृष्टिपथम अकारान्तः पुल्लिङ्गः दृष्टिपथशब्दः द्वितीया विभक्तिः एकवचनम् आगतः अकारान्तः पुल्लिङ्गः आगतशब्दः प्रथमा विभक्तिः एकवचनं कम्बलवान् तकारान्तः पुल्लिङ्गः कम्बलवत् शब्दः प्रथमा विभक्तिः एकवचनं कः सर्वनाम पुल्लिङ्गः किं शब्दः प्रथमा विभक्तिः एकवचनम् अपि अव्ययः पान्थः अकारान्तः पुल्लिङ्गः पान्थशब्दः प्रथमा विभक्तिः एकवचनं दृष्टिपथ कम्बलवान् कः विशेषणे पान्थः विशेष्यः दृष्टेः पंथाः दृष्टिपथः तम दृष्टिपथम इसी बीच उन दोनों के कोई कम्बलवान पथिक दृष्टि में आया ततस्तौ सममन्येतां यत् यह अस्य कम्बलं निस्सारयति स एव श्रेयान् इति ततः अव्ययः तौ सर्वनाम पुल्लिङ्ग तत्शब्दः प्रथमा विभक्तिः द्विवचनं सममन्येतां संपूर्वक मनज्ञाने धातुः लङ्लकार प्रथमपुरुषः द्विवचनं यत् अव्ययः यह सर्वनाम पुल्लिङ्ग यत् शब्दः प्रथमा विभक्तिः एकवचनम् अस्य सर्वनाम पुल्लिङ्ग इदं शब्दः षष्ठी विभक्तिः एकवचनं कम्बलम् अकारान्तः पुल्लिङ्गः कम्बलशब्दः द्वितीया विभक्तिः एकवचनं निस्सारयति निस्पूर्वक सारी धातु लट् लकार प्रथमपुरुषः एकवचनं सः सर्वनाम पुल्लिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनम् एव अव्ययः श्रेयान् सकारान्तः पुल्लिङ्गः श्रेयस् शब्दः प्रथमा विभक्तिः एकवचनम् इति अव्ययः। उसके बाद वे दोनों स्वीकार किए कि जो इसका कंबल निकालेगा वह ही श्रेष्ठ है। तदा आदौ पवनः अग्रेसरः अभवत् तदा अव्ययः आदौ इकारान्तः पुल्लिङ्गः आदिशब्दः सप्तमी विभक्तिः एकवचनं पवनः
अकारान्तः पुल्लिङ्गः पवनशब्दः प्रथमा विभक्तिः एकवचनम्। अग्रेसरः अकारान्तः पुल्लिङ्गः अग्रेसरशब्दः प्रथमा विभक्तिः एकवचनम्। अभवत् भूसुत्तायां धातुः लङ्लकार प्रथमपुरुषः एकवचनम्। तब वायु आगे आया। स यथा यथा कम्बलम् अपहर्तुं प्रबलं प्रावहत् तथा तथा स पथिकः दृढ़तरं कम्बलं प्रावृणोत्। सः सर्वनामपुल्लिङ्ग तत्शब्दः प्रथमा विभक्तिः एकवचनं। यथा अव्ययः कम्बलम् अकारान्तः पुल्लिङ्गः कम्बलशब्दः द्वितीया विभक्तिः एकवचनम्। अपहर्तुम् अव्ययः प्रबलम् अकारान्तः पुल्लिङ्गः प्रबलशब्दः द्वितीया विभक्तिः एकवचनं। प्रावहत् प्रपूर्वक वह प्रापणे धातुः लङ्लकार प्रथमपुरुषः एकवचनं। तथा अव्ययः सः सर्वनामपुल्लिङ्ग तत्शब्दः प्रथमा विभक्तिः एकवचनं। पथिकः अकारान्तः पुल्लिङ्गः पथिकशब्दः प्रथमा विभक्तिः एकवचनं। दृढतरम् अकारान्तः पुल्लिङ्गः दृढतरशब्दः द्वितीया विभक्तिः एकवचनं। कम्बलम् अकारान्तः पुल्लिङ्गः कम्बलशब्दः द्वितीया विभक्तिः एकवचनं। प्रावृणोत् प्रपूर्वक व्रीय आवरणे धातुः लङ्लकार प्रथमपुरुषः एकवचनम्। सः विशेषणं पथिकः विशेष्यः। वह जैसे जैसे कंबल को हटाने के लिए जोर से बहा वैसे वैसे वह पथिक कंबल को जोर से लपेटा। ततो महतावेशेन वायुरवहत्। ततः अव्ययः महता तकारान्तः पुल्लिङ्गः महत् शब्दः तृतीया विभक्तिः एकवचनम्। आवेशेन अकारान्तः पुल्लिङ्गः आवेशशब्दः तृतीया विभक्तिः एकवचनं। वायुः उकारान्तः पुल्लिङ्गः वायुशब्दः प्रथमा विभक्तिः एकवचनम्। अवहत् वह प्रापणे धातुः लङ्लकार प्रथमपुरुषः एकवचनम्। महता विशेषणम् आवेशेन विशेष्यः। उसके बाद वायु बहुत क्रोध से बहा। सन्निधौ स्थिताः तरवः अकम्पन्त। सन्निधौ इकारान्तः पुल्लिङ्गः सन्निधिशब्दः सप्तमी विभक्तिः एकवचनं। स्थिताः अकारान्तः पुल्लिङ्गः स्थितशब्दः प्रथमा विभक्तिः एकवचनं। तरवः उकारान्तः पुल्लिङ्गः तरुशब्दः प्रथमा विभक्तिः एकवचनम्। अकम्पन्त कपिचलने धातुः लङ्लकार प्रथमपुरुषः बहुवचनम्। स्थिताः विशेषणं तरवः विशेष्यः। पास में स्थित पेड़ कंपे। महीधरा अपि किंचिदचलन स्वस्थानात्। महीधराः अकारान्तः पुल्लिङ्गः महीधरशब्दः प्रथमा विभक्तिः बहुवचनम्। अपि अव्ययः किंचित् अव्ययः अचलन चलगतौ धातुः लङ्लकार प्रथमपुरुषः बहुवचनं। स्वस्थानात् अकारान्तः नपुंसकलिङ्गः स्वस्थानशब्दः पंचमी विभक्तिः एकवचनम्। स्वस्य स्थानं स्वस्थानं तस्मात् स्वस्थानात्। पहाड़ भी अपने स्थान से थोड़ा हिले। स पान्थोपि चालितः स्थानात् स्थानम्। सः सर्वनामपुल्लिङ्ग तत्शब्दः प्रथमा विभक्तिः एकवचनं। पान्थः अकारान्तः पुल्लिङ्गः पान्थशब्दः प्रथमा विभक्तिः एकवचनम्। अपि अव्ययः चालितः अकारान्तः पुल्लिङ्गः चालितशब्दः प्रथमा विभक्तिः एकवचनं। स्थानात् अकारान्तः नपुंसकलिङ्गः स्थानशब्दः पंचमी विभक्तिः एकवचनं। स्थानम् अकारान्तः नपुंसकलिङ्गः स्थानशब्दः द्वितीया विभक्तिः एकवचनम्। सः विशेषणं पान्थः विशेष्यः। वह पथिक भी एक स्थान से दूसरे स्थान को हिला। परम कंबलम दृढ़तमम् एव धृतवान्। परम अव्ययः कंबलम अकारान्तः पुल्लिङ्गः कम्बलशब्दः द्वितीया विभक्तिः एकवचनं। दृढ़तमम् अकारान्तः नपुंसकलिङ्ग अकारान्तः पुल्लिङ्गः दृढ़तमशब्दः द्वितीया विभक्तिः एकवचनम्। एव अव्ययः धृतवान् तकारान्तः पुल्लिङ्गः धृतवत् शब्दः प्रथमा विभक्तिः एकवचनम्। पर कंबल को जोर से ही पकड़ा। एवं चिरेणापि तस्य शरीरात् कंबलम् आक्रष्टुं न शक्नोत् प्रभञ्जनः। एवं अव्ययः चिरेण अकारान्तः नपुंसकलिङ्ग चिरशब्दः तृतीया विभक्तिः एकवचनम्। अपि अव्ययः तस्य सर्वनामपुल्लिङ्ग तत्शब्दः षष्ठी विभक्तिः एकवचनं। शरीरात् अकारान्तः नपुंसकलिङ्ग शरीरशब्दः पंचमी विभक्तिः एकवचनं। कंबलम्
अकारान्तः पुल्लिङ्गः कम्बलशब्दः द्वितीया विभक्तिः एकवचनम् आक्रष्टुम् कृशविलेखने धातुः आक्रष्टुम् अव्ययः न अव्ययः अशक्नोत् शक्लृ शक्तौ धातुः लङ्लकार प्रथमपुरुषः एकवचनं प्रभञ्जनः अकारान्तः पुल्लिङ्गः प्रभञ्जनशब्दः प्रथमा विभक्तिः एकवचनम्। ऐसे बहुत समय पश्चात भी उसके शरीर से कंबल हटाने को वायु समर्थ नहीं हुआ। खिन्नवदनः सः तदा अपसृतः। खिन्नवदनः अकारान्तः पुल्लिङ्गः खिन्नवदनशब्दः प्रथमा विभक्तिः एकवचनं सः सर्वनाम पुल्लिङ्ग तत्शब्दः प्रथमा विभक्तिः एकवचनं तदा अव्ययः अपसृतः अकारान्तः पुल्लिङ्गः अपसृतशब्दः प्रथमा विभक्तिः एकवचनं। खिन्नं वदनं यस्य सः खिन्नवदनः। तब खिन्न वदन वह हट गया। ततः मरीचि पुरतो अभवत्। ततः अव्ययः मरीचि। नकारान्तः पुल्लिङ्गः मरीचिन् शब्दः प्रथमा विभक्तिः एकवचनं पुरतः अव्ययः अभवत् भूसत्तायां धातुः लङ्लकार प्रथमपुरुषः एकवचनं। उसके बाद सूर्य आगे आया। शनैः शनैः च चण्डमपतत् चण्डमतपत्। शनैः अव्ययः च अव्ययः चण्डम् अकारान्तः पुल्लिङ्गः चण्डशब्दः द्वितीया विभक्तिः एकवचनम् अतपत् तपसन्तापे धातुः लङ्लकार प्रथमपुरुषः एकवचनं। धीरे धीरे उग्रतप यथा यथा तीव्रतराः अभवन् तस्य किरणाः तथा तथा असह्यो अभवत् स शरीरदाह तस्य पथिकस्य। यथा अव्ययः तीव्रतराः अकारान्तः पुल्लिङ्गः तीव्रतरशब्दः प्रथमा विभक्तिः बहुवचनम् अभवन् भूसत्तायां धातुः लङ्लकार प्रथमपुरुषः एकवचनं तस्य सर्वनाम पुल्लिङ्ग तत्शब्दः षष्ठी विभक्तिः एकवचनं किरणाः अकारान्तः पुल्लिङ्गः किरणशब्दः प्रथमा विभक्तिः बहुवचनं तथा अव्ययः असह्यः अकारान्तः पुल्लिङ्गः असह्यशब्दः प्रथमा विभक्तिः एकवचनम् अभवत् भूसत्तायां धातुः लङ्लकार प्रथमपुरुषः एकवचनं सः सर्वनाम पुल्लिङ्ग तत्शब्दः प्रथमा विभक्तिः एकवचनं शरीरदाहः अकारान्तः पुल्लिङ्गः शरीरदाह शब्दः प्रथमा विभक्तिः एकवचनं तस्य सर्वनाम पुल्लिङ्ग तत्शब्दः षष्ठी विभक्तिः एकवचनं पथिकस्य अकारान्तः पुल्लिङ्गः पथिकशब्दः षष्ठी विभक्तिः एकवचनं। तीव्रतराः विशेषणं किरणाः विशेष्यः। असह्यः विशेषणं शरीरदाहः विशेष्यः तस्य विशेषणं पथिकस्य विशेष्यः। सोढुं योग्यः सह्यः न सह्यः असह्यः। जैसे जैसे उसके किरण तीव्रतर हुए वैसे वैसे उसका शरीरदाह असह्य हुआ। अचिरादेव घर्मावृतं शरीरं वीक्ष्य कम्बलमपाकरोत् स पान्थः। अचिरात् अव्ययः एव अव्ययः घर्मावृतम् अकारान्तः नपुंसकलिङ्ग घर्मावृतशब्दः द्वितीया विभक्तिः एकवचनं शरीरम् अकारान्तः नपुंसकलिङ्ग शरीरशब्दः द्वितीया विभक्तिः एकवचनं वीक्ष्य अव्ययः कम्बलम् अकारान्तः पुल्लिङ्गः कम्बलशब्दः द्वितीया विभक्तिः एकवचनम् अपाकरोत् अपपूर्वक डुक्रीकरणे धातुः लङ्लकार प्रथमपुरुषः एकवचनं सः सर्वनाम पुल्लिङ्ग तत्शब्दः प्रथमा विभक्तिः एकवचनं पान्थः अकारान्तः पुल्लिङ्गः पान्थशब्दः प्रथमा विभक्तिः एकवचनं। घर्मावृतं विशेषणं शरीरं विशेष्यः सः विशेषणं पान्थः विशेष्यः। घर्मेण आवृतं घर्मावृतं तत् घर्मावृतं। शीघ्र ही पसीने से युक्त शरीर को देखकर वह पथिक कंबल को हटाया। उपाविशत निकटवर्तिनो वृक्षस्य छायायाम् उपाविशत उपपूर्वक विषय प्रवेशने धातुः लङ्लकार प्रथमपुरुषः एकवचनं निकटवर्तिनः नकारान्तः पुल्लिङ्गः निकटवर्तिन शब्दः षष्ठी विभक्तिः एकवचनं वृक्षस्य अकारान्तः पुल्लिङ्गः वृक्षशब्दः षष्ठी विभक्तिः एकवचनं छायायाम् आकारान्तः स्त्रीलिङ्गः छाया शब्दः सप्तमी विभक्तिः एकवचनं। निकटवर्तिनः विशेषणं वृक्षस्य विशेष्यः। निकटे वर्तितुं शीलं यस्य सः निकटवर्ती तस्य निकटवर्तिनः। समीप में स्थित वृक्ष के छाया में बैठा।
प्राक्षिपच्च कम्बलं भूमौ। प्राक्षिपत् प्रपूर्वक क्षिप प्रेरणे धातुः लङ्लकार प्रथमपुरुषः एकवचनं च अव्ययः कम्बलम् अकारान्तः पुल्लिङ्गः कम्बलशब्दः द्वितीया विभक्तिः एकवचनं भूमौ इकारान्तः स्त्रीलिङ्गः भूमिशब्दः सप्तमी विभक्तिः एकवचनम्। और कंबल को भूमि पर फेंका। एवं सवित्रा लीलयैव जितोऽसौ समयः। एवं अव्ययः सवित्रा ऋकारान्तः पुल्लिङ्गः सवितृशब्दः तृतीया विभक्तिः एकवचनं लीलया आकारान्तः स्त्रीलिङ्गः लीलाशब्दः तृतीया विभक्तिः एकवचनम् एव अव्ययः जितः अकारान्तः पुल्लिङ्गः जितशब्दः प्रथमा विभक्तिः एकवचनम् असौ सर्वनाम पुल्लिङ्ग अधस् शब्दः प्रथमा विभक्तिः एकवचनं समयः अकारान्तः पुल्लिङ्गः समयशब्दः प्रथमा विभक्तिः एकवचनम् असौ विशेषणं समयः विशेष्यः। ऐसे सूर्य के द्वारा सरलता से ही वह नियम जीता गया। पक्षिणां बलमाकाशः मत्स्यानामुदकं बलं मारुतस्य बलं वेगः तरणेरातपो बलम्। पक्षिणां नकारान्तः पुल्लिङ्गः पक्षिण शब्दः षष्ठी विभक्तिः बहुवचनं बलम अकारान्तः नपुंसकलिङ्ग बलशब्दः प्रथमा विभक्तिः एकवचनम् आकाशः अकारान्तः पुल्लिङ्गः आकाशशब्दः प्रथमा विभक्तिः एकवचनं मत्स्यानाम् अकारान्तः पुल्लिङ्गः मत्स्यशब्दः षष्ठी विभक्तिः बहुवचनम् उदकम् अकारान्तः नपुंसकलिङ्ग उदकशब्दः प्रथमा विभक्तिः एकवचनं बलम् अकारान्तः नपुंसकलिङ्ग बलशब्दः प्रथमा विभक्तिः एकवचनं मारुतः अकारान्तः पुल्लिङ्गः मारुतशब्दः षष्ठी विभक्तिः एकवचनं बलम अकारान्तः नपुंसकलिङ्ग बलशब्दः प्रथमा विभक्तिः एकवचनं वेगः अकारान्तः पुल्लिङ्गः वेगशब्दः प्रथमा विभक्तिः एकवचनं तरणेः इकारान्तः पुल्लिङ्गः तरणेशब्दः षष्ठी विभक्तिः एकवचनम् आतपः अकारान्तः पुल्लिङ्गः आतपशब्दः प्रथमा विभक्तिः एकवचनं बलम् अकारान्तः नपुंसकलिङ्ग बलशब्दः प्रथमा विभक्तिः एकवचनं। पक्षियों का बल आकाश है, मछलियों का बल जल, वायु का बल वेग और सूर्य का बल आतप। इति 15 पाठः।